इयम् आकाशवाणी सम्प्रति वार्ताः श्रूयन्ताम्। प्रवाचकः जतिन शर्मा। आदौ मुख्य वार्ताः। प्रधानमन्त्री नरेन्द्र मोदी यूपीआई व्यवस्थां भारतस्य डिजिटल परिशोधन यात्रायाः प्रमुख परिवर्तन बिन्दुः वर्तते इति प्राख्यापयत्। सहैव एतस्यै 11 देशेषु परिचालनेन सह वैश्विक मान्यता च लब्धा। केन्द्रसर्वकारेण पश्चिमबङ्गालसर्वकारः योग्यावेदकेभ्यः नागरिकता प्रमाणपत्र वितरणाय CAA इत्यस्यान्तर्गतम् अधिकृतः। राष्ट्रियसुरक्षापरामर्शदः अजित डोभालः अद्य बीजिंग नगरे चीन विदेशमन्त्रिणा वांग यी इत्यमुना सह भारत-चीन सीमविषये विशेषप्रतिनिधिवार्तां करिष्यति। संयुक्तराज्येन सर्वेभ्यः H-1B सीमा अन्तर्गत आवेदनेभ्यः अतिरिक्तस्य 65,200,300 डॉलर परिमितस्य शुल्कस्य प्रस्तावः कृतः। अथ वार्ताः विस्तरेण। यूपीआई इत्यनेन डिजिटल परिशोधन व्यवस्थायां परिवर्तनेन सह भारते 10 वर्षाणि सम्पूरितानि। अद्य एषा व्यवस्था भारतस्य डिजिटल परिशोधन व्यवस्थायाः मेरुदण्डरूपेण उद्भूता अस्ति। 16अधिक-2000 वर्षे प्रारब्धायाः अस्याः व्यवस्थायाः व्यवहारसङ्ख्यायां प्रायः 13,000 गुणिता वृद्धिः सञ्जाता। अत्रावसरे प्रधानमन्त्री नरेन्द्र मोदी यूपीआई सेवाप्रणालीं श्लाघमानः सामाजिकसञ्चारपटले अलिखत् यत् यूपीआई भारतस्य डिजिटल परिशोधनयात्रायां कश्चन महत्त्वपूर्णः परिवर्तनात्मकश्च बिन्दुः सिद्धः। वित्तमन्त्रालयानुसारं 16-17 च आर्थिकवर्षे यत्र केवलं 1.78 कोटि व्यवहाराः अभवन्, तत्रैव 2000तमस्य 25-26 च वर्षे एषा संख्या समेध्य 62,124 कोटि व्यवहारात्मिका अजायत। केन्द्रसर्वकारेण पश्चिमबङ्गालसर्वकारः नागरिकता संशोधन अधिनियमस्यान्तर्गतं वादश्रवणाय योग्यावेदकेभ्यः नागरिकता प्रमाणपत्राणि दातुं च अधिकारो दत्तः। केन्द्रीयगृहमन्त्रालयेन अस्मिन् सन्दर्भे एका राजपत्र अधिसूचना प्रकाशिता। मुख्यमन्त्री सुवेन्दु अधिकारी वार्ताहरान् असूचयत् यत् प्रायः 63,000-200,000 आवेदकेषु एतावता 23,000 जनाः योग्याः घोषिताः। तेभ्यः नागरिकता प्रमाणपत्राणि च वितरितानि। सः अवदत् यत् अवशिष्ट आवेदनानाम् अपि शीघ्रतया कार्याचरणं भविष्यति। सम्बन्धमण्डलाधिकारिणां माध्यमेन च प्रमाणपत्राणि प्रदास्यन्ते। मुख्यमन्त्रिणा धार्मिक उत्पीडनकारणात् बाङ्ग्लादेशात् समागताः जनाः CAA इत्यस्यान्तर्गतं नागरिकतायै आवेदनं कर्तुं प्रार्थिताः। भारतस्य राष्ट्रियसुरक्षापरामर्शदः अजित डोभालः अद्य बीजिंग नगरे चीन विदेशमन्त्रिणा वांग यी इत्यमुना सह भारत-चीन-सीम्नोः विवादसमाधानाय उभयोः देशयोः सम्बन्धानां विकासाय च विशेषप्रतिनिधिस्तरीयवार्तायां भागम् अगृह्णात्। इयं वार्ता अतीव महत्त्वपूर्णा मन्यते, यतो हि आगामिनि सेप्टेम्बर् मासस्य 12-13 दिनाङ्कयोः नवदिल्ल्याम् आयोज्यमानस्य ब्रिक्स शिखरसम्मेलनस्य कृते चीनराष्ट्रपतिनः श्री जिनपिङ्गस्य भारतयात्रायाः पूर्वम् इयम् आयोजिता। अस्याः यात्रायाः पूर्वं द्विदिवसीययात्रायां बीजिंग नगरं सम्प्राप्तः श्री डोभालः चीन उपराष्ट्रपतिना हांग जेंग इत्यमुना सह सौहार्दमेलनम् अकरोत्। बीजिंग नगरस्थेन भारतीय दूतावासेन सूचितं यत् उभयोः देशयोः शीर्षनेतृभिः कृतस्य सन्धेः अनुसारेण सीमाक्षेत्रेषु शान्तेः सुस्थिरतायाश्च सुदृढीकरणाय अथ च आर्थिक-राजनीतिक-बहुपक्षीयमञ्चेषु द्विपक्षीयसम्बन्धानां संवर्धनाय उपायाः चर्चिताः। उपवेशने उपराष्ट्रपतिना हान महोदयेन प्रतिपादितं यत् भारत-चीनदेशाभ्यां द्विपक्षीयसम्बन्धाः रणनीतिक-दीर्घकालिकदृष्टिकोणेन अवलोकनीयाः, परिपालनीयाश्च। नेतृभ्यां निर्धारितानां महत्त्वपूर्णसहमतीनां क्रियान्वयनं च
मिलित्वा कर्तव्यम् इति। संस्कृतवार्तायाः संस्करणमिदम् इदानीम् आकाशवाणीतः प्रसार्यते। सममेव अयं कार्यक्रमः आकाशवाण्याः अन्तर्जालपटले www.newsonair.gov.in इत्यत्र अथ न्यूज़ ऑन एआईआर चलदूरभाषीयतन्त्रांशे अपि समुपलब्धो भविष्यति। केन्द्रीय वित्तमन्त्री निर्मला सीतारामनः अद्यारभ्य कनाडा संयुक्तराज्यामेरिकादेशयोः आधिकारिकयात्रायां भविष्यति। द्वैपाक्षिक आर्थिक-वित्तीय सहभागितायाः सुदृढीकरणं, निवेशसम्बन्धानां विनिमयः, वैश्विक आर्थिक-प्राथमिकतासु सहकारप्रवर्धनं च अस्याः यात्रायाः केन्द्रबिन्दवः भविष्यन्ति। श्रीमती सीतारामनः प्रमुखैः सीईओ इत्येतैः अध्यक्षैः वरिष्ठप्रतिनिधिभिः च सह निवेशवर्तुलोत्पीठिका सम्मेलने अपि भागं ग्रहीष्यति। रक्षामन्त्री राजनाथसिंहः DRDO द्वारा विकसिताः सर्वाः पारम्परिकप्रक्षेपास्त्रप्रणाल्यः प्रौद्योगिक्यः देशस्य अन्तः उत्पादनार्थं भारतीयरक्षा उद्योगाय हस्तान्तरणाय अनुमोदितवान्। अस्य उपक्रमस्य उद्देश्यं परिचालनक्षमतां वर्धयितुम्, आयात अवलम्बनं न्यूनीकर्तुं, देशीयमूल्यवर्धनं कर्तुं च अस्ति इति अस्माकं संवाददात्रा उक्तम्। नागरिकविमाननमन्त्रिणा के राममोहन नायडू इत्यमुना प्रोक्तं यत् विगतेषु वर्षेषु कार्गो कार्याणि निरन्तरं वर्धमानानि सन्ति, यत्र प्रायः 40% यावत् परिमाणं वर्धितमस्ति। नवदिल्ल्यां वार्ताहरैः सह वार्तालापं कुर्वन् श्रीनायडुः अवदत् यत् सर्वकारः सम्पूर्णे देशे वैश्विकमानकवायु कार्गो केन्द्राणि सौकर्यतया निर्मातुम् इच्छति। सः अवदत् यत् प्रधानमन्त्रिणा नरेन्द्रमोदिना देशे लॉजिस्टिक्स् जालस्य विस्ताराय महत्त्वं प्रदीयते। एयर इण्डिया फुकेट् दिल्ली विमानयानघटनायाः विषये श्रीनायडुः अवदत् यत् विमानदुर्घटना अन्वेषणविभागः अन्वेषणं कुर्वन्नस्ति। प्रारम्भिकप्रतिवेदनं शीघ्रमेव आगमिष्यति। मुख्यनिर्वाचनायुक्तः ज्ञानेशकुमारः अवदत् यत् बूथस्तरीय अधिकारिणः भारतस्य लोकतन्त्रस्य आधारस्तम्भाः सन्ति। उत्तरप्रदेशस्य 2-दिवसीययात्रायाम् आगतः मुख्यनिर्वाचनायुक्तः अद्य लखनऊनगरे प्रायः 500 यावत् बूथस्तरीय अधिकारिभिः सह संवादकार्यक्रमे भागम् अगृह्णात्। कार्यक्रमः निर्वाचनप्रक्रियाम् अधिकप्रभावयुक्तं, पारदर्शिकं, सुलभं, नागरिककेन्द्रितं च कर्तुं केन्द्रितः आसीत्। श्रीकुमारः अवदत् यत् प्रत्येकः बूथस्तरीयः अधिकारी मतदातॄणां मध्ये समर्पणस्य, पारदर्शितायाः च कृते प्रसिद्धः अस्ति। सूचनाप्रसारणमन्त्रालयस्य प्रकाशनविभागेन अस्य 26-अधिक-2000 फेडरेशन ऑफ इंडियन पब्लिशर्स अवार्ड्स फॉर एक्सीलेंस इन बुक प्रोडक्शन इत्यस्मिन् 7 पुरस्काराः विजिताः। विभागस्य पत्रिकाः, पुस्तकानि, हिंदी, आंग्ल, उर्दू भाषाणां सन्दर्भप्रकाशनानि च विभिन्नेषु वर्गेषु स्वीकृतानि सन्ति। महानिदेशकः प्रकाशनविभागः डॉक्टर धीरज काकड़िया इत्येषः अवदत् यत् विभागेन प्रकाशितानि पुस्तकानि राष्ट्रियविकासेन, साहित्येन, संस्कृत्या, कलया, समकालीनविषयैः च सह पाठकानाम् आमन्त्रणे महत्त्वपूर्णभूमिकां निर्वहन्ति। संयुक्तराज्यस्य गृहसुरक्षाविभागेन सर्वेभ्यः H-1B वीजा आवेदकेभ्यः वर्तमानशुल्कमतिरिच्य $65,200 परिमितस्य नूतनशुल्कस्य प्रस्तावः कृतः। गृहसुरक्षाविभागेन प्रकाशितायाः विज्ञप्तेः अनुसारम् इदं प्रस्तावितशुल्कम् आवेदनसमर्पणकाले देयं भविष्यति इति वार्ताः।